राहुस्तुतिः महाशीर्षी महावक्त्रो महादंष्ट्रो महायशाः अतनुश्चोर्ध्वकेशश्च पीडां दहतु मे तमः इति राहुस्तुतिः। राहुस्तुतिः महाशीर्षी महावक्त्रो महादंष्ट्रो महायशाः अतनुश्चोर्ध्वकेशश्च पीडां दहतु मे तमः इति राहुस्तुतिः। राहुस्तुतिः महाशीर्षी महावक्त्रो महादंष्ट्रो महायशाः अतनुश्चोर्ध्वकेशश्च पीडां दहतु मे तमः इति राहुस्तुतिः। राहुस्तुतिः महाशीर्षी महावक्त्रो महादंष्ट्रो महायशाः अतनुश्चोर्ध्वकेशश्च पीडां दहतु मे तमः इति राहुस्तुतिः। राहुस्तुतिः महाशीर्षी महावक्त्रो महादंष्ट्रो महायशाः अतनुश्चोर्ध्वकेशश्च पीडा